ओम श्री गुरुभ्यो नमः। नमो नमः। अस्माकं प्राचीनशास्त्रेषु सत्यस्य महत्त्वस्य व्याख्यानानि बहुविधानि सन्ति। सर्वेषां सारः अयमेव यत् सर्वेषु कालेषु सत्यं हि मनुष्यस्य धर्मः मित्रमपि। सत्यस्य शक्तिः अद्य अयं विषयः मम भाषणस्य। सामान्यतः जनानां मनसि केचन प्रश्नाः सन्ति। अस्मिन् जगति अद्यतनकाले किमर्थम् एतावत् दुःखम्? जनानां कः दोषः? तेषां दुःखस्य कारणं किम्? उदाहरणाय प्रथमतया कोविड-19 विषाणुः आगच्छत्। तदनन्तरं तस्य परिवर्तनं भूत्वा ओमैक्रान् आगच्छत्। एवमेव अन्याः नूतनाः विषाणवः नितराम् उत्पद्यन्ते। केभ्यश्चित् वर्षेभ्यः पूर्वं तु H1N1 आसीत्। भगवान् श्रीकृष्णः भगवद्गीतायां किमवदत् किञ्चित् अवधानं करवाम। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। तात्पर्यम् एवमस्ति। यदा जनाः धर्मम् अरक्षित्वा पापं कुर्वन्ति तदा येन केनापि रूपेण भगवान् अवतरति। श्रीकृष्णः अर्जुनं सर्वदा अवदत्, धर्मस्य हानिं मा कुरु, सदैव सत्कर्म कुरु इति। सत् अद्यतनकाले अस्मिन् जगति जनानां महती अपि च अपायकरी समस्या अस्ति यत् ते सत्यं न पालयन्ति। अल्पस्य कारणस्य कृते जनाः असत्यं वदन्ति, नेतारः असत्यं वदन्ति, बहवः वणिजः असत्यं वदन्ति, शिशवः मातापितरौ असत्यं वदन्ति, कर्मचारिणः कार्यालये असत्यं वदन्ति। सत्यस्य पालनं कर्तुमिच्छुकाः जनाः तु विरलाः सन्ति। सत्यम् अत्यन्तं शक्तिमत्, दिव्यं च, अपि च कर्मणः प्रधाना शक्तिः अस्ति। धर्मस्य ग्लानिः कदा भवति? यदा जनाः सत्यं न पालयन्ति तदा धर्मस्य ग्लानिः भवति। अतः सत्यं तु सर्वथा पालनीयम्। ये जनाः सत्यं पालयन्ति ते भगवतः एकम् अदृश्यं कौस्तुभं मणिं प्राप्नुवन्ति। किम् अस्ति तत्? कीदृशम् अस्ति तत्? अग्रिमेषु प्रसङ्गेषु शृणवाम, जानाम च। एकदा ऋषिकेशप्रदेशे एकस्य विश्वविख्यातस्य आध्यात्मिकगुरोः आश्रमे घटितः एषः प्रसङ्गः। सः आदरणीयः गुरुदेवः यदा तस्य शरीरे आसीत् तत्समये घटितः एषः प्रसङ्गः। तत्समये आध्यात्मिकमार्गे आसक्ताः शिष्याः नदीतीरे लघुकुटीरेषु न्यवसन्। प्रतिगुरुवासरं गुरुः शिष्येभ्यः प्रवचनं ददाति स्म। सम्प्रदायतः अन्येषु दिनेषु शिष्याः आश्रमस्य बहुविधानि कर्माणि कुर्वन्ति स्म। तर्हि कस्मिंश्चित् गुरुवासरे प्रवचनश्रवणार्थं 22 शिष्याः तेषां समादिष्टे आसन्दे उपविष्टाः आसन्। प्रवचनसमये गुरोः समीपं सेवायै एकः शिष्यः तिष्ठति स्म। जलं वा उपनेत्रं वा अथवा अन्यत् किमपि आवश्यकं चेत् सः शिष्यः तादृशीः सर्वाः सेवाः करोति स्म। गुरुः तत्र उपविष्टानां सर्वेषां नामानि जानाति स्म। प्रवचनं ददन् गुरुः अकस्मात् एकं शिष्यं नाम्ना सम्बुध्य
तस्य कर्णे अन्यमेकं शिष्यं निर्दिश्य अवदत्, मया निर्दिष्टस्य शिष्यस्य आसन्दं निभृतं निर्हरतु इति। तदा सः शिष्यः गुरोः एताम् आज्ञां प्राप्य सम्भ्रान्तः जातः। अज्ञात्वा सः गुरुं पृष्टवान्, हे प्रभो, कीदृशी आज्ञा एषा इति। तदा गुरुः अवदत्, आज्ञायाः पालनं कुरु, अग्रे मम दायित्वम्। गुरोः आज्ञायाः पालनं कुर्वन् सः शिष्यः निभृतं निर्दिष्टस्य शिष्यस्य आसन्दं निर्हृतवान्। तथापि सः निर्दिष्टः शिष्यः भूमौ न अपतत्। यथा पूर्वम् आसन्दे उपविष्टः आसीत् तथैव अदृष्टबलात् निराधारं वायौ उपविष्टवान्। तत्सर्वं दृष्ट्वा अन्याः शिष्याः सम्भ्रान्ताः जाताः। 5 निमेषाः व्यतीताः, किन्तु सः निर्दिष्टः शिष्यः भूमौ न अपतत्। 5 निमेषेभ्यः परं यदा गुरोः प्रवचनं समाप्तं तदा सः निर्दिष्टः शिष्यः भूमौ अपतत्। सर्वे शिष्याः गुरोः पादपूजां कृतवन्तः, अपि च तस्य विस्मयकरस्य प्रसङ्गस्य कारणं पृष्टवन्तः। तदा गुरुः अवदत्, मया निर्दिष्टः शिष्यः कस्यांश्चित् परिस्थित्याम् अपि सत्यं पालयति। बाल्यकालात् अद्यपर्यन्तं परिहासाय अपि तेन असत्यं कदापि न उक्तम् इति मया ज्ञातः। तस्य ध्यानं सर्वदा मयि एव अस्ति, अतः सः भूमौ न अपतत्। भवन्तः सर्वे पतितुं शक्नुवन्ति, किन्तु सः कदापि न पतेत्। सत्यस्य पालनेन तस्मिन् एका प्रबला शक्तिः विद्यते। तया शक्त्या सः मयि साक्षात् भगवन्तं पश्यति। यदि सर्वे जनाः एवमेव सत्यं पालयेयुः तर्हि जगति किमपि दुःखं कदापि न भवेत्। सत्यस्य शक्तिं विवृणोति एषः प्रसङ्गः। इदानीं द्वितीयप्रसङ्गं कथयामि। एषः प्रसङ्गः पुराणे लिखितः अस्ति। कश्चन मुनिः तस्य 3 शिष्यैः सह अन्यं ग्रामं प्रति गच्छति। तस्य ग्रामस्य जनाः मुनिं कस्मैश्चित् विधेः कृते आमन्त्रयन्ते। निश्चयेन आगमिष्यामि इति उक्त्वा मुनिः तेभ्यः वचनं ददाति। गमनदिने महती वृष्टिः आरब्धा। नदी प्रभसा वहति। पर्वतात् अम्बुपातः वेगेन स्रवति। नाविकाः तस्मिन् वातावरणे नौकां चालयितुं निराकुर्वन्ति। तदा शिष्याः किं कर्तव्यतया मुनिं पृच्छन्ति, हे प्रभो, इदानीं किं करणीयम्? तदा मुनिः अवदत्, चिन्ता मास्तु, निश्चयेन गन्तव्यम्। प्रथमं युष्मासु एकः मम हस्तं धरतु, द्वितीयः प्रथमस्य हस्तं धरतु, तृतीयः द्वितीयस्य हस्तं धरतु। एवं हि अस्माकं शृङ्खला भवति। तथैव अहं नद्याः उपरि चलिष्यामि, यूयम् अनुसरत। किन्तु प्रथमम् अहं हरे कृष्ण वदामि। युष्माभिः अपि तथैव वक्तव्यम्। परपक्षप्राप्तिं पर्यन्तं के अपि सांसारिकविषयाः न चिन्तयितव्याः, अपि च निरन्तरं हरे कृष्ण वक्तव्यम्। एवं हि ते 4 शृङ्खलया नद्याः उपरि चलन्तः हरे कृष्ण जपन्तः परपक्षस्थितं ग्रामं प्राप्नुवन्ति।
तत्रत्याः जनाः तत् अद्भुतं दृश्यं दृष्टवन्तः। तत्रत्यं कार्यं समाप्य यथा मुनिः शिष्यान् शृङ्खलया नीतवान् तथैव आश्रमम् आनयति। आश्रमस्य समीपस्थितस्य कस्यचित् ग्रामस्य जनाः महत्यां वृष्ट्याम् अपि च उग्रायाः नद्याः उपरि शिष्यैः सह प्रवासं कुर्वन्तं मुनिं दृष्टवन्तः। तत् अद्भुतं दृश्यं दृष्ट्वा ते स्तब्धाः जाताः। तस्य ग्रामस्य कश्चन भक्तः एतत् दृष्ट्वा अवदत्, अहमपि कृष्णभक्तः अस्मि। बाल्यकालात् नित्यं श्रीकृष्णस्य पूजां करोमि। नित्यं परमभक्त्या हरे कृष्ण इत्येतस्य जपमपि करोमि। अहमपि एवमेव नद्याः उपरि चलितुं शक्नोमि इति उक्त्वा सः नद्याः उपरि चलितुं प्रयतते। तत्क्षणमेव सः नद्यां निमज्ज्य जलप्रवाहे प्लवते। सर्वे जनाः मिलित्वा तं रक्षन्ति। तस्य मनसि एका शङ्का उत्पद्यते। अहमपि हरे कृष्ण एव उक्तवान् खलु, किन्तु नद्याः उपरि चलितुं न शक्तवान्। किमर्थम्? स्नानं कृत्वा सः मुनिं तस्य कारणं प्रष्टुं गच्छति। तदा मुनिः कथयति, महद्वृष्टेः विषये अहं सम्यक् ज्ञातवान्। अतः मया सह एतान् 3 शिष्यान् चित्वा नीतवान्। अहम् अन्यान् शिष्यान् न नीतवान्। बाल्यकालात् अद्यपर्यन्तं वयम् असत्यं कदापि न उक्तवन्तः। स्वप्ने अपि असत्यं कदापि न उक्तवन्तः। अद्य भवान् सत्यस्य शक्तिं दृष्टवान्। भवान् श्रीकृष्णस्य विशेषः परमभक्तः अस्ति, अस्मिन् न कोऽपि संशयः। किन्तु भवान् येन केनापि कारणेन बहुवारम् असत्यम् उक्तवान्। असत्यस्य कथनेन दिव्यशक्तिः क्षयति, अपि च जीवनं नरकः इव सञ्जायते। सत्यस्य शक्तिः वस्तुतः धर्मस्य शक्तिः। अतः धर्मो रक्षति रक्षितः इति उच्यते। सत्यस्य पालनम् एव अस्ति धर्मः। जनाः बह्वीः नरसेवाः कुर्वन्ति, किन्तु यावत् पर्यन्तं ते सत्यं न पालयन्ति तस्याः नरसेवायाः ते फलं न प्राप्नुवन्ति। नरसेवां कुर्वन्तः यदि ते असत्यं पालयन्ति वदन्ति च तादृश्याः नरसेवायाः कोऽपि उपयोगः न भवति। नरसेवां कुर्वन्तः ये सत्यं पालयन्ति ते धर्मम् उत्थापयन्ति। नरसेवार्थं कर्मणा सह सत्यं तु आवश्यकम्। यः सत्यं पालयति भगवान् तेन सह सर्वदा भवति। एषः सारः द्वितीयप्रसङ्गस्य। अग्रिमप्रसङ्गः भगवतः श्रीकृष्णस्य मित्रस्य एका प्रसिद्धा कथा। सा कथा वयं सर्वे जानीमः। श्रीकृष्णस्य मित्रस्य नाम सुदामा। यद्यपि सुदामा श्रीकृष्णस्य मित्रं ज्ञानी च आसीत्, तथापि सः कियत् दारिद्र्यम् अनुभूतवान्। किमर्थं? तेन केवलम् एकवारम् असत्यम् उक्तम्। तेन कारणेन सः तावत् महत् कष्टम् अनुभूतवान्। एते प्रसङ्गाः अस्मान् सविस्तरं सत्यस्य शक्तेः विषये प्रबोधयन्ति। यदि जनाः सत्यं न पालयन्ति तर्हि निश्चितं सर्वं विनश्यति। अस्मिन् जगति इयतः दुःखस्य इदमेव कारणम्।
अतः जीवने सत्यं पालनीयं, धर्मः रक्षणीयः, नरसेवा करणीया। तेन एव वयं सुखं प्राप्नुमः। अन्ते एतानि शाश्वतानि वचनानि अत्र वक्तुमिच्छामि। सत्यमेव ईश्वरः, सत्यं वद धर्मं चर, सत्यमेव जयते। गुरुदेवस्य दिव्यचरणयोः समर्पितं महान् धन्यवादः।